नित्याषोड नित्याषोड शिकारूपायै नमः शिकारूपायै नमः नित्याषोडशिकारूपायै नमः नित्याषोडशिकारूपायै नमः श्रीकण्ठार्ध शरीरिण्यै नमः शरीरिण्यै नमः श्रीकण्ठार्धशरीरिण्यै नमः श्रीकण्ठार्धशरीरिण्यै नमः प्रभावत्यै नमः प्रभावत्यै नमः प्रभारूपायै नमः प्रभारूपायै नमः प्रसिद्धायै नमः प्रसिद्धायै नमः परमेश्वर्यै नमः परमेश्वर्यै नमः मूलप्रकृत्यै नमः प्रकृत्यै नमः मूलप्रकृत्यै नमः मूलप्रकृत्यै नमः अव्यक्तायै नमः अव्यक्तायै नमः व्यक्त स्वरूपिण्यै नमः स्वरूपिण्यै नमः व्यक्ताव्यक्तस्वरूपिण्यै नमः व्यक्ताव्यक्तस्वरूपिण्यै नमः व्यापिन्यै नमः व्यापिन्यै नमः